ओम श्री गुरुभ्यो नमः। हरि ओम। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः स्वस्थ्यै स्मृता पतिमदेव शुभां ददासि। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। दारिद्र्यदुःखभयहारिणिका त्वधन्या सर्वोपकारकरणाय सदार्थचित्ता। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः स्वस्थ्यै स्मृता पतिमदेव शुभां ददासि। तां महावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयङ्गावश्वं पुरुषानहम्। दारिद्र्यदुःखभयहारिणिका त्वधन्या सर्वोपकारकरणाय सदार्थचित्ता। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः स्वस्थ्यै स्मृता पतिमदेव शुभां ददासि। अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषदाम्। दारिद्र्यदुःखभयहारिणिका त्वधन्या सर्वोपकारकरणाय सदार्थचित्ता। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः स्वस्थ्यै स्मृता पतिमदेव शुभां ददासि। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। दारिद्र्यदुःखभयहारिणिका त्वधन्या सर्वोपकारकरणाय सदार्थचित्ता। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः स्वस्थ्यै स्मृता पतिमदेव शुभां ददासि। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टावतारां तां पद्मिनीं शरणमहं प्रपद्ये। लक्ष्मीर्मे नश्यतां त्वां वृणे दारिद्र्यदुःखभयहारिणिका त्वधन्या सर्वोपकारकरणाय सदार्थचित्ता। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः स्वस्थ्यै स्मृता पतिमदेव शुभां ददासि। ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽतबिल्वः तस्य फलानि तपसा ददन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः। दारिद्र्यदुःखभयहारिणिका त्वधन्या सर्वोपकारकरणाय सदार्थचित्ता। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा। श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। दुर्गे स्मृता हरसि भीतिमशेषगन्धोः
स्वस्थ्यै स्मृतामतिमतीव शुभान् ददासि उपैतु मां देवसखः कीर्तिष्ठमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे दारिद्र्यदुःखभयहारिणि तात्त्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः दुर्गे स्मृता हरसिद्धेतुमशेषजन्मोः स्वस्थ्यै स्मृतामतिमतीव शुभान् ददासि क्षत्पिपासामलान् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्मृत मे गृहात् दारिद्र्यदुःखभयहारिणिकात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः दुर्गे स्मृता हरसिद्धेतुमशेषजन्मोः स्मृतामतिमतीव शुभान् ददासि ब्रह्मद्वारान् नित्यमुष्टाङ्करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् दारिद्र्यदुःखभयहारिणिकात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः दुर्गे स्मृता हरसिद्धेतुमशेषजन्मोः स्वस्थ्यै स्मृतामतिमतीव शुभान् ददासि मनसः काममाभूतिं वाचः सत्यमशीमयि पशूनागुं रूपमन्त्रस्य मयि श्रीश्रयतान्यशा दारिद्र्यदुःखभयहारिणिकात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः दुर्गे स्मृता हरसिद्धेतुमशेषजन्मोः स्वस्थ्यै स्मृतामतिमतीव शुभान् ददासि कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् श्रीं ह्रीं श्रीं दारिद्र्यदुःखभयहारिणिकात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः दुर्गे स्मृता हरसिद्धेतुमशेषजन्मोः स्वस्थ्यै स्मृतामतिमतीव शुभान् ददासि आपस्रजन्तु स्निग्धानि चिक्लीतवस मे गृहे दिश देवीं मातरं श्रियं वासय मे कुले दारिद्र्यदुःखभयहारिणिकात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी नमः दुर्गे स्मृता हरसिद्धेतुमशेषजन्मोः स्वस्थ्यै स्मृतामतिमतीव शुभान् ददासि आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः दारिद्र्यदुःखभयहारिणिकात्वदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये
प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः दुर्गे स्मृता हरतिभीमशेषजन्तोः स्वस्थै स्मृतामतिमतिर्वधां ददासि आर्द्रायः करणीं यष्टिं कुण्डलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः दारिद्र्यदुःखभयहारिणिकात्मदन्या सर्वोपकारकरणाय सदानन्दचिता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः दुर्गे स्मृता हरतिभीमशेषजन्तोः स्वस्थै स्मृतामतिमतिर्वधां ददासि तां न आवह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् दारिद्र्यदुःखभयहारिणिकात्मदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः दुर्गे स्मृता हरतिभीमशेषजन्तोः स्वस्थै स्मृतामतिमतिर्वधां ददासि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् दारिद्र्यदुःखभयहारिणिकात्मदन्या सर्वोपकारकरणाय सदार्थचित्ता श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा।